श्री गणेशाय नमः। हरि ओम। गायत्री रहस्योपनिषदः। ओम स्वस्ति सिद्धम्। ओम नमो ब्रह्मणे। ओम नमस्कृत्य याज्ञवल्क्यऋषिः स्वयंभुवं परिपृच्छति। हे ब्रह्म गायत्र्या उत्पत्तिं श्रोतुमिच्छामि। अथा तो वसिष्ठः स्वयंभुवं परिपृच्छति। यो ब्रह्मा सो ब्रह्मोवाचः। ब्रह्मज्ञानोत्पत्तिः प्रकृतिं व्याख्यास्यामः। को नाम स्वयंभुपुरुषा इति तेन अङ्गुलीमध्यमानात् सलिलं भवतः सलिलात् फेनं भवतः फेनात् बुद्बुदं भवतः बुद्बुदात् अण्डं भवतः अण्डात् ब्रह्मा भवतः ब्रह्मणो वायुर्भवतः वायोरग्निर्भवतः अग्निः ओंकारो भवतः ओंकारात् व्याहृत्या भवतः व्याहृत्या गायत्री भवतः गायत्र्या सावित्रं भवतः सावित्र्या सरस्वती भवतः सरस्वत्याः सर्वे वेदा अभवन् सर्वेभ्यो वेदेभ्यो सर्वे लोका अभवन् सर्वेभ्यो लोकेभ्यो सर्वे प्राणिनो अभवन्। अथा तो गायत्री व्याहृतयश्च प्रवर्तन्ते। काच गायत्री काश्च व्याहृतयः। किं भूः किं भुवः किं स्वः किं मा किं जन किं तप किं सत्यं किं तत् किं सवितुः किं वरेण्यं किं भर्गः किं देवस्य किं धीमहि किं धिया किं या किं न किं प्रचोदयात्। ओम भूरिति भूलोको भुव इति अंतरिक्षलोकः स्वारिति स्वर्गलोकः महा इति महार्लोकः जन इति जनलोकः तप इति तपलोकः सत्यमिति सत्यलोकः तदिति तदसौ तेजोमयं देवो देवो अग्निर्देवताः सवितुरिति सविता सावित्रम् आदित्य वै वरेण्यामिति यत्र प्रजापतिः भर्ग इति आपो वै भर्ग देवश्च इति इन्द्रो देवो देवदत्त इति स इन्द्र तस्मात् सर्पुरुषो नाम रुद्रः। धीमहि इति अंतरात्मा धिय इति अंतरात्मा परः जा इति सदाशिवपुरुषानु इति अस्माकं स्वधर्मैः प्रचोदयातीति प्रचोदित कामम् इमां लोकान् प्रत्याश्रयते यः परो धर्मम् इति एषा गायत्री।
सा च किङ्गोत्रा कति अक्षरा कति पादा कति कुक्षया कानि शीर्षाणि संख्यायन् गोत्रा सा चतुर्विंशति अक्षरा गायत्री त्रिपादा चतुष्पादा पुनस्तस्य चत्वारः पादा खट्कुक्षिका पञ्चशीर्षाणि भवन्ति के च पादा काश्च कुक्षया कानि शीर्षाणि ऋग्वेदो अस्याः प्रथमा पादो भवति यजुर्वेदा द्वितीया पादः सामवेदस्तृतीया पादः चतुर्वेदा चतुर्थपादः पूर्वादिक प्रथमा कुक्षिर्भवति दक्षिणा द्वितीया कुक्षिर्भवति पश्चिमा तृतीया कुक्षिर्भवति उत्तरा चतुर्थी कुक्षिर्भवति ऊर्ध्वश्च पञ्चमी कुक्षिर्भवति अधश्च षष्ठी कुक्षिर्भवति व्याकरणो अस्याः प्रथमा शीर्षो भवति शिक्षा द्वितीया कल्पस्तृतीया निरुक्तश्चतुर्थः ज्योतिषामयम् इति पञ्चम कादिका को वर्णा किमायतनं कः स्वरा किं लक्षणं कानि अक्षर देवतानि के ऋषय कानि छन्दांसि का शक्तया कानि तत्त्वानि के चायवयवा पूर्वायां भवतु गायत्री मध्यायां भवतु सावित्री पश्चिमायां भवतु सरस्वती रक्ता गायत्री श्वेता सावित्री कृष्णा सरस्वती पृथिवी अन्तरिक्षं द्यौरयतनानि अकार उकार मकार रूपो उदात्तादिस्वरात्मिकः पूर्वा संध्या हंसवाहिनी ब्रह्मी मध्यमा वृषभवाहिनी माहेश्वरी पश्चिमा गरुणवाहिनी वैष्णवी पूर्वांकालिका संध्या गायत्री कुमारी रक्ता रक्तांगी रक्तवासिनी रक्तगन्धमाल्यानुलेपनिः पाशाङ्कुशा अक्षमाला कमण्डलुवरस्ता हंसारूढा ब्रह्मदेवेत्या ऋग्वेदसहिता आदित्या पथगामिनीः भूमण्डलवासिनीः मध्याह्नकालिका संध्या सावित्री युवती श्वेतांगी श्वेतवासिनीः श्वेतगन्धमाल्यानुलेपनी त्रिशूलडमरुहस्ताः वृषभारूढा रुद्रदेवेत्या यजुर्वेदा सहिताः आदित्या पथगामिनी भूलोके व्यवस्थिताः सायं संध्या सरस्वती वृद्धा कृष्णांगी कृष्णवासिनी कृष्णगन्धमाल्यानुलेपनः शङ्खचक्रमः वैहस्ता गरुणारूढा विष्णुदेवेत्याः सामवेदसहिता आदित्या पथगामिनी स्वर्गलोकव्यवस्थिताः अग्निर्वायुर्सूर्यरूपा अवाहनीः गार्ह्यपत्या दक्षिणाग्निरूपः ऋग्यजुः सामरूपा भूर्भुवः
स्वरिति व्याहृतिरूपा प्रातर्मध्याह्ना तृतीया श्रवणात्मिका सत्परजस्तमसो गुणात्मिकाः जागृति स्वप्न सुसुप्तरूपः वसुरुद्रादित्यारूपा गायत्री त्रिष्टो जगती रूपा ब्रह्मा शंकर विष्णुरूपा इच्छा ज्ञान क्रिया शक्ति रूपा स्वराड विराड वषड ब्रह्मरूपीति प्रथमं वाग्नेयं द्वितीयं प्रजापत्यं तृतीयं सौम्यं चतुर्थमीशानं पंचमं आदित्यं कष्टं आर्यपातं सप्तमं मैत्रा अष्टमं भगदेवतं नवमं आर्यमणं दशमं सवित्रं एकादशम् त्वाष्टं द्वादशं पौष्टं त्रयोदशं इन्द्राग्नं चतुर्दशं वायव्यं पंचदशं वामदेवं षोडशं मैत्रावरुणं सप्तदशं भ्रातृव्यम् अष्टादशं वैष्णवम् एकोनविंशं वामनं 20 वैश्वादेवं एकविंशं रौद्रं द्वादशं कौवीरं त्रयोविंशम् आश्विनं चतुर्विंशं ब्रह्ममिति प्रत्यक्षरदेवतानि प्रथमं वसिष्ठं द्वितीयं भरद्वाजं तृतीयं गार्ग्यं चतुर्थम् औपमन्यं पंचमं भार्गवं षष्ठं शाण्डिल्यं सप्तमं लोहितम् अष्टमं वैष्णवं नवमं सतातपं दशमं सनत्कुमारम् एकादशं वेदव्यासं द्वादशं शुक्रं त्रयोदशं पराशर्यं चतुर्दशं पौण्ड्रकं पंचदशं क्रतुं षोडशं दाक्षं सप्तदशं काश्यपेयम् एकादशम् आत्रेयम् एकोनविंशं गस्तं 20 उदालकम् एकविंशम् अंगिरसं द्वाविंशं नमकेतुं त्रयोविंशं औद्रं मौद्गाल्यं चतुर्विंशम् अंगिरसं वैश्वामित्रमिति प्रत्यक्षराणं ऋषयो भवन्ति गायत्री त्रिष्टो जगति अनुष्टो पंक्ति बृहति उष्णिक अदितिरिति त्रियावृतेन छन्दांसि प्रतिपादन्ते प्रहलादिनी प्रज्ञा विश्वाभद्र विलासिनी प्रभशान्ता मा कान्ति स्पर्शा दुर्गा सरस्वती विरूपा विशालाक्षी शालिनी व्यापिनी विमला तमोपहारिणी सूक्ष्मवया पद्मालया विरजा विश्वरूपा भद्रा कृपा सर्वतोमुख इति चतुर्विंशतयो निगदन्ते पृथिवी वायु आपो तेजो तेजो वायुराकाश गंध रसरूप स्पर्श शब्दवाक्यानि पादपायुपस्तात्पक्षु श्रोत्र जिह्वा घ्राण मनोबुद्धिरहंकार चित्तज्ञानानीति प्रत्यक्षराणं तत्त्वानि प्रतीयन्ते चंपकायातसिः कुंकुम पिंगलेन्द्रनीलाग्नि प्रबोध्यत सूर्य विद्युतारक सरोज गौर मरकत शुक्ल कुंदेन्दुः शंख पाण्डुनेत्र नितोत्पलः
चंदना गुरु कस्तूरी गुरुचना घनसार शनिभं प्रत्यक्षरं मनुस्मृत्य समस्तपातकोपपातकात् महापातकात् गमनागम्यं गोहत्या ब्रह्मात् भ्रूणहत्या वीरहत्या पुरुषहत्या अजन्मकृतहत्या स्त्रीहत्या गुरुहत्या पितृहत्या प्राणहत्या चराचरहत्या अवक्षवक्षणा प्रतिग्रह स्वकर्म विच्छेदनम् स्वामी आर्तिहीन कर्म करण परधनयपहरणः शूद्रान भोजन शत्रुमारण चंडाली गमनादि समस्त पाप अपहरणार्थं संस्मरेतः पूर्वाब्रह्मसीकान्तो विष्णुः रुद्रचक्षुषी चन्द्रादित्यौः कर्णौ शुक्र बृहस्पति नासापुटेऽस्मिन् दन्तौष्टे सन्धि मुखं मरुतस्तनु पश्वादयो हृदयं परजन्यम् उर्माकाशो नाभिरग्निः कटीन्द्राग्नि जघनं प्रजापत्यामुरु कैलासमूलं जननीं विश्वदेवै जङ्गे शिशिरागुल्पानि पृथिवी वनस्पत्यादिनखानि महती स्तीनि नवग्रहाः आस्त्रीकेतुर्मासास्त्रीतु सन्ध्या कालस्द्वयस्पालनं संवत्सरुः निमेषु अहोरात्रामिति भागदेवीं गायत्रीं शरणामहं प्रपद्ये जायिदं गायत्री राश्यम् अधीते तेन सहस्रं तत्तेन ऋतुसहस्रमिष्टं भवति जायिदं गायत्री राश्यम् अधीते दिवसकृतपापं नशयति प्रातर्मध्याह्नयोः कर्माशकृतानि पापानि नाशयन्ति सायं प्रातरधियानो जन्मकृतपापं नशयति जायिदं गायत्रीरस्यं ब्रह्मणं पठेत तेन गायत्र्याः कष्टिसहस्रलक्षाणि जप्तानि भवन्ति सर्वान् वेदान् अधीतो भवति सर्वेषु तीर्थो स्नातो भवति पेपानाता पूतो भवति अभक्षभक्षणात् पूतो भवति बृखलिगमनातः पूतो भवति ब्रह्मचारी भवति पंक्तिषु सत्पानात् पूतो भवति अष्टौ ब्राह्मणान् गृहीत्वा ब्रह्मलोकं स गच्छति इति याः भगवान् ब्रह्मा इति गायत्री उपनिषदो हरिः ॐ सहनातु सहना भुनक्तु सावीर्यं करवावहै तेजस्विनामवधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः।